प्रधानमंत्री नरेंद्र मोदी अद्य हिमाचल प्रदेश से मंडी जनपदे भाजपा युवांदोलन से युवा विजय संकल्प जन यात्रा संबोधयिष्यति। समस्त राज्यात् लक्षाधिकाः यूनः युवानः जनयात्रायां प्रतिभागं कुर्युः इति संभावनाः। यात्रा विषये दलीय सामान्य कार्यकर्तृभिः सह राज्य युवसु अपि समुत्साहः। केन्द्रीय गृहमंत्री अमित शाहस्य बिहार यात्रायाः अन्तिमः द्वितीयश्च दिवसः। असौ अद्य चतुर्निरीक्षण सीमावर्ती पीठ भवनोद्घाटनेन सहैव बीएसएफ एसएसबी आईटीबीपी इत्येतेषां महानिदेशकैः सह सीमा सुरक्षा संदर्भे विधास्यति समीक्षोपवेशनम्। भाजपा कार्यकर्तृभिः सह अपि उपवेशनम् असौ विधास्यति। विदेश मंत्री डॉक्टर एस जयशंकर अद्य संयुक्त राष्ट्र महासभया विश्वस्य नेतृन् संबोधयिष्यति। अतो प्राक् डॉक्टर जयशंकर इंडो पैसिफिक क्वाड उपवेशने अभी सम्मिलितः। अत्र मानवीय सहायता आपात सहायोद्धार सहभागस्य दिग्निर्देशेषु अपि तेन हस्ताक्षराणि विहितवान्। राष्ट्रपति द्रौपदी मुर्मू अद्य राष्ट्रपति भवने 20-21 वर्षाय राष्ट्रीय सेवा योजना पुरस्कारान् दास्यति। स्वैच्छिक सामुदायिक सेवा माध्यमेन छात्राणां व्यक्तित्वस्य चरित्रस्य च विकासस्य प्राथमिकोद्देश्यै सह प्रारब्धा आसीत् राष्ट्रीय सेवा योजना। ईराने हिजाब विरोधी प्रदर्शनेषु अधुना पर्यन्तं प्रायः 40 जनानां मृत्युः। संयुक्त राष्ट्रः ईरान सुरक्षाबलं प्रदर्शनकारिणो विरुद्ध्य अनावश्यक बलप्रयोगाय निषेधात्मकम् आग्रहं कृतवान्। भारत ऑस्ट्रेलिया दलयोः मध्ये क्रीडितायां द्वितीयस्यां क्रीडायां भारतेन ऑस्ट्रेलिया दलं 6 पराजितम्। रोहित शर्मणा विहितं भद्रतर प्रदर्शनं 20 कन्दुकेषु 44 धावनांकैः प्लेयर ऑफ द मैच रूपेण असौचितः। श्रृंखला 1-1 इति समम्। अभिवादये, अहमस्मि तेजप्रकाशः, अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ इदानीं वार्ताः विशदय्य। प्रधानमंत्री नरेंद्र मोदी अद्य हिमाचल प्रदेश से मंडी इति स्थले भाजपा युवा मोर्चा इत्येतस्याः युववाहिन्याः विजय संकल्प समागमं संबोधयिष्यति। एतस्मिन् समागमे राज्याल्लक्षाधिकाः संख्याकाः युवजनानः भागं भजिष्यन्ति इति संभाव्यते। मंडी इति स्थले आयोजयिष्यमाणं समागमं आलक्ष्य दलस्य सामान्य कार्यकर्तृषु राज्यस्य युवजनेषु च अत्युत्साहः दृश्यते। हिमाचल प्रदेशे अस्य वर्षस्य अन्ते संभावित विधानसभा निर्वाचनानि आलक्ष्य एषः समागमः महत्वपूर्णो वर्तते। केन्द्रीय गृहमंत्री अमित शाहस्य बिहार यात्रायाः अन्तिमो द्वितीयश्च दिवसः। अद्य असौ चतुर्निरीक्षण सीमावर्ती पीठानां फतेहपुर पेकटोला बेरिया आमगाची रानीगंज इत्येषां भवनस्य उद्घाटनं विधास्यति। अमित शाहः जनपदस्य बीएसएफ सीमा सुरक्षा बलस्य संकुले बीएसएफ एसएसबी आईटीबीपी इत्येतेषां महानिदेशकैः अधिकारिभिः सह सीमा सुरक्षा विषये समीक्षात्मकम् उपवेशनं करिष्यति। अनेन सहैव सः भाजपा कार्यकर्तृभिः अपि उपवेशनं करिष्यति। दिल्ल्यै गमनात् प्राक् गृहमंत्री किशनगंजस्य माता गुजरी महाविद्यालये स्वातन्त्र्यस्य अमृत महोत्सव विषये आयोजित सुन्दर सुभूमि कार्यक्रमे भागं ग्रहीष्यति। गृहमंत्री बूढ़ीकाली मंदिरे अपि पूजार्चनां विधास्यति। बिहारस्य पूर्णियायां प्राप्तः केन्द्रीय गृहमंत्री अमित शाहः राजद जदयू दलयोः प्रबलतया स्वतीक्ष्णवचो बाणैः प्रहृतवान्। संभावनाः क्रियन्ते यत् नवीन प्रशासनागमनान्ते भाजपा दलेन बिहाराभियानं प्रारब्धं वर्तते। एवं भूते अमित शाहः सीमांचल क्षेत्रेषु प्राप्नोति यद्धि राजनैतिक रूपेण निर्णायकत्वेन वर्तते विशेषतो विपक्षिभ्यः। स जनभावना सभां संबोधयन् उक्तवान् यत् 24-20 आगामि निर्वाचनेषु एतन् महागठबंधनस्य इतिश्रीः भविता।
नीतीशकुमार आरजेडी दलेन कांग्रेस दलेन सह प्रशासनं निर्माय बिहारस्थ जनैः विश्वासघातं कृतवान् इत्यपि एवं आरोपितः असौ। तेन बिहारस्य सीमावर्तिजनाः उक्ताः यत् तैर्न भेदव्यं नरेन्द्र मोदी प्रशासनं वर्तते। अमितशाहेन उक्तं यत् तद्दलं स्वार्थसत्ता राजनीतिस्थाने सेवा विकास राजनीतेः पक्षधरं वर्तते। संयुक्त राज्य अमेरिकायाः न्यूयॉर्क नगरे प्रचाल्यमानां संयुक्त राष्ट्रस्य साधारण सभा अतिरिच्य विदेशमंत्री डॉक्टर एस जयशंकरः पैसिफिक क्वाड उपवेशने अपि सहभागं कृतवान्। एतस्मिन् उपवेशने क्वाड मानवीय सहायतां आपत् सहायोद्धार सहभागं च अभिलक्ष्य दिङ्निर्देशेषु हस्ताक्षराण्यपि अभवन्। अत्रावसरे विदेशमन्त्रिणा उक्तं यत् क्वाड संवादः रचनात्मक कार्यसूच्याम् अग्रे वर्धते। वयं सार्वजनिक वस्तूनां वितरणे परस्परं मिलित्वा कार्यं कुर्मः। अस्माकं प्रयासः विशिष्ट रूपेण वयं HADR इति सहभागितायां हस्ताक्षराणि कुर्वन्तः स्म। एतां वयं टोक्यो नगरे अन्तिमरूपं प्रदत्तवन्तः यद् अत्यन्तं सामयिकं वर्तते। Repercussions of the Ukraine conflict. We are seeing climate events and emergencies probably on an unprecedented scale. Given the turbulent times, I think it's particularly important that we, the Quad, go further in the constructive agenda that we have set for ourselves, that we work together on the delivery of public goods, that our efforts, and particularly what we are signing today, the HADR partnership, which we discussed and finalized in Tokyo, is, I think, extremely timely. राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य राष्ट्रपतिभवने 20-21 वर्षाय राष्ट्रियसेवायोजना पुरस्कारान् अर्पयिष्यति दास्यति। राष्ट्रियसेवायोजना केन्द्रीययोजना अस्ति यो हि 1961 स्वैच्छिकसामुदायिकसेवामाध्यमेन छात्रयूनां व्यक्तित्वचरित्रविकासस्य प्राथमिकोद्देश्यैः प्रारब्धा आसीत्। राष्ट्रियसेवायोजनायाः वैचारिक आधारः महात्मागान्धिनो आदर्शैः प्रेरितः वर्तते। राष्ट्रीय सेवा योजनायाः आदर्शवाक्यं स्वयं से पहले आप, यदि अंग्रेजी भाषायां नॉट मी बट यू, अर्थात नाहं पूर्वं भवान् वर्तते। राष्ट्रीय सेवा योजना स्वयं सेवक सामाजिक महत्व प्रकरणेषु कार्यं करोति, यानी नियमित विशेष शिविर गतिविधिभिः समुदायस्य आवश्यकताः ध्यात्वा विकसितानि भवन्ति। प्रधानमंत्री नरेन्द्र मोदी ह्यः शुक्रवासरे गुजरातस्य एकतानगरे दृश्य श्रव्यांतर्जालीय माध्यमेन पर्यावरण मंत्रिणां राष्ट्रीय सम्मेलनस्य उद्घाटनं कृतवान्। अत्रावसरे प्रधानमंत्री उक्तवान् यद् विकास परियोजनानां यथासमयं पूर्त्या अर्थव्यवस्थायां पर्यावरणे च लाभाः भवन्ति। अर्बन नक्सल इति विरोधिजनान् अन्ताराष्ट्रियोपद्रवितत्वानि च प्रति प्रधानमंत्री जनान् सूचितवान्। तेनोक्तं यत् कार्यपद्धत्यां परिवर्तनं कृत्वा विकास परियोजनाभ्यः शीघ्रं अनुमतिः प्रयच्छेत्। प्रधानमंत्री विकास परियोजनाभिः पर्यावरणं ये लाभाः अभवन् तेषाम् उदाहरणानि अपि प्रदत्तवान्। तेनोक्तं यदनेन कार्बनोत्सर्जनेन नैयून्यं संजातम्। देहल्याः प्रगतिमैदान इत्येतस्मिन् स्थले निर्मितया सुरंगया एव प्रतिवर्षं 13,000 टन मितात्मकं कार्बनोत्सर्जनम् अपि अल्पम् अभवत्। ये एकता नगर में ये हमारी आंखें खोलने वाला उदाहरण है, कैसे अर्बन नक्सलों ने, विकास विरोधियों ने इस इतने बड़े प्रकल्प को, सरदार सरोवर डैम को रोक के रखा था। जो काम की शुरुआत नेहरू जी ने की थी वो काम पूरा हुआ मेरा आने के बाद, और आज वही एकता नगर पर्यावरण का तीर्थ क्षेत्र बन गया। मतलब कितना झूठ चलाया था, और ये अर्बन नक्सल आज भी चुप नहीं है, आज भी उनके खेल खेल रहे हैं। उनके झूठ पकड़े गए वो भी स्वीकार करने को तैयार नहीं है। अब उनको अब राजनीतिक समर्थन मिल जाता है कुछ लोगों का। हिमाचल प्रदेशे विधानसभा निर्वाचनेभ्यः उत्सुकता आरब्धा। एतस्मिन्नेव क्रमे भारतस्य मुख्य निर्वाचन आयुक्तस्य राजीव कुमारस्य, निर्वाचन आयुक्तस्य अनूप चंद्र पांडे इत्येतस्य च नेतृत्वे निर्वाचन आयोगस्य एकम उच्चस्तरीयं दलं हिमाचले वर्तते। एतदष्टसदस्यात्मकं दलं विधानसभा निर्वाचनानां संजातानां समीक्षायै त्रिदिवसीय सम्मेलनयात्रायाम् अस्ति। एतस्मिन् अवसरे मुख्य निर्वाचन आयुक्तः राजीव कुमारः उक्तवान् यद् वयं सर्वैः राजनैतिकदलैः सह उपवेशनं कृतवन्तः, त एभ्यः सूचनां प्राप्तवन्तः यत् कथं स्वच्छरूपेण निष्पक्षरूपेण च निर्वाचनानि स्युः।
एतदनन्तरं तेन राज्यस्य मुख्य सचिवेन महानिदेशकेन स्वास्थ्य सचिवेन सह च उपवेशनं कृत्वा सूचना प्राप्ता। विदेश मन्त्रालयः कनाडायां उषित भारतीय नागरिक विद्यार्थिभ्यो शिक्षायै यात्रायै कनाडां च गन्तृभ्यो भारतीयभ्यः सावधानं स्थातुम् उक्तवान्। तत्र वर्धमान घृणापराध सांप्रदायिक हिंसा भारत विरोधी गतिविधि घटनाः संवीक्ष्य अयं परामर्शः मन्त्रालयेन प्रवर्तितः। विदेश मन्त्रालयः कनाडायां भारतीयोच्चायोगः महावाणिज्यिक दूतावासश्च तत्रत्याधिकारिणो घटना विषयाः वार्ताः कृताः। तैः एतेषाम् अपराधानां निरीक्षणाय समुचितं विधानाय आग्रहः विहितः। मन्त्रालयः उक्तवान् यद् अधुना पर्यन्तं दोषिणो विरुध्य न किञ्चित् कार्यजानम् आलक्षितम्। परामर्शे एतदपि अभिहितं यद् भारतीय नागरिकाः विद्यार्थिनश्च टोरेंटो वैंकोवर इत्यत्र भारतीय महावाणिज्यिक दूतावासे अथ च ओटावा इत्यत्र भारतीयोच्चायोगे पंजीकरणं कारयेयुः। पंजीकरणं अन्तर्फलक माध्यमेन उत मदद पोर्टल madad.gov.in कारणाय अभिहितम्। अनेन हि उच्चायोग महावाणिज्यिक दूतावासः कनाडायां मुषित भारतीयैर् आपातस्थितौ भद्रतर विधिना संपर्कं साधयिष्यति इति आलक्ष्यते। केन्द्रीय स्वास्थ्य परिवार कल्याण मंत्री डॉक्टर मनसुख मांडवियः आयुष्मान भारत प्रधानमंत्री जनारोग्य योजनायाः चतुर्वर्ष पूर्त्यवसरे आयुष्मान भारत डिजिटल मिशन इत्येतस्याः योजनायाः एकवर्ष पूर्त्यवसरे च आगामी रविवासरे आरोग्य मंथन 2022 इत्येतस्य समारोहस्य उद्घाटनं करिष्यति। कार्यक्रमे असौ PMGAY इत्येतया योजनाया लाभान्वितजनैः सह संवादं विधास्यति। एतस्मिन् अवसरे इलेक्ट्रॉनिक्स सूचना प्रौद्योगिकी मंत्री च अश्विनी वैष्णवः स्वास्थ्य परिवार कल्याण राज्यमंत्री डॉक्टर भारती प्रवीण पवारः नीति आयोगस्य च सदस्यः डॉक्टर VK पॉल अपि उपस्थितः भविष्यन्ति। एतदतिरिच्य कार्यक्रमे राज्यानां केन्द्रशासित प्रदेशानां च वरिष्ठाधिकारिणोपि उपस्थिताः सन्ति। एतस्मिन् द्विदिवसीये कार्यक्रमे उद्योग शिक्षा क्षेत्राणां प्रतिनिधयः सहभागमपि विधास्यन्ति। ईराने हिजाब विरोधि प्रदर्शनेषु अधुना पर्यन्तं प्रायः 40 जनानां मृत्युः। संयुक्तराष्ट्रः ईरान सुरक्षाबलं प्रदर्शनकारिणो विरुध्य अनावश्यक बलप्रयोगाय निषेधात्मकम् आग्रहं कृतवान्। विज्ञान प्रौद्योगिकी मंत्री जितेंद्र सिंह पेंसिल्वेनियायाः पिट्सबर्गे नगरे आयोजिते ग्लोबल क्लीन एनर्जी एक्शन फोरम इत्येतस्मिन् मंचे सहभागं कृतवान्। अत्र असौ अन्ताराष्ट्रियं समुदायम् उक्तवान् यत् भारतं स्वच्छोर्जायाः क्षेत्रे मुख्य सहभागितया सह स्वोर्जा परिदृश्ये परिवर्तनमानेतुं कार्यरतं वर्तते। भारतं 70+ शून्योत्सर्जनस्य लक्ष्यं प्राप्स्यति इति तेनोक्तं यद् भारतं 30+ 50 गीगावाट मितात्मिकां जीवाश्मरहित ऊर्जायाः उत्पादनक्षमतां प्राप्तये 50% मितात्मिकाः ऊर्जावश्यकताः नवीकरणाय स्रोतेषु स्थानान्तरणार्थं सहमतिः अपि तेन प्रकटिता। भारत ऑस्ट्रेलिया दलयोः मध्ये क्रीडितायां द्वितीयस्यां क्रीडायां भारतेन विजयः अधिगतः। तिसृणां क्रीडानां 20-20 एषा द्वितीया क्रीडा नागपुरस्य विदर्भ प्रांगणे क्रीडिता। वर्षाभाव प्रभावित क्रीडाद्वन्द्वे 8-8 कन्दुकानाम् अभवन्। अत्र हि भारतीय दलेन आदौ कन्दुकक्षेपणं स्वीकृत्य ऑस्ट्रेलिया दलेन मैथ्यू वेड इत्येतस्य च 43 5 हानिपुरस्सरं 90 समर्जिताः। एतल्लक्ष्यं भारतेन रोहित शर्मणः भद्रतर प्रदर्शनेन 4 6 सम्प्राप्तम्। विजयानेन सहैव भारतीय दलं श्रृंखलायां पुनरागत्य 1-1 इति समानस्थितौ वर्तते। प्रियाः दर्शकाः, वार्तावली इति कार्यक्रमस्य प्रसारणम् अद्य सायं 6:30 भविष्यति। तस्यैव पुनः प्रसारणं श्वः रविवासरे प्रातः 7:30 भविष्यति। परोपकाराय सतां विभूतयः। स्वच्छोर्जा तादृशम् ऊर्जा स्रोतः अस्ति यद्वारा कार्बन पदार्थोत्सर्जनम् न भवति। अगर आप वकील बन जाते हैं तो आपके पास सिस्टम का एक समझ भी होता है और बोलने की जो क्षमता है उसको दबाना भी मुश्किल होता है। सो द आइडिया वॉज आप पहले अपने आप को ट्रेन कीजिए
और फिर इन बातों पे बात करना शुरू कीजिए। दर्शकाः वार्तावली कार्यक्रमस्य एतस्य प्रसारणं शनिवासरे सायं 6 वादने भविष्यति। कार्यक्रमस्य पुनः प्रसारणं रविवासरे प्रातः 7:30 वादने भविष्यति। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।